पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्।
ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्।
ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्।
ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्। ॐ पार्वतीशाय विद्महे ब्रह्मरेशाय च धीमहि तन्नः शिवः प्रचोदयात्।